पार्वती पञ्चस्तोत्र धराधरेन्द्र नन्दिनी शशङ्कमालिसङ्गिनि सुरेशक्तिवर्धिनि नितान्तकान्तकामिनि निशाचरेन्द्रमर्दिनि त्रिशूलशूलधारिणि मनोव्यथाविदारिणि श्रीवत नोतु पार्वती भुजङ्गतल्पशामिनि महोग्रकान्तभागिनि प्रकाशपुञ्जदायिनी विचित्रचित्रकारिणि प्रचण्डशत्रुधर्षिणि दयाप्रवाहवर्षिणि सदा सुभाग्यदायिनी शिवतनोतु पार्वती प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पनाकपाणिधारिका गिरीशरोगमालिका समस्तभक्तपालिका पीयूषपूर्णवर्षिका उभाग्यरेखमर्जिका शिवतनोतु पार्वती ततश्चर्यति नायिका जगत्परा प्रहेलिका विशुद्धभावसाधिका सुधासरि प्रवाहिका प्रयत्नय पक्षपौषिका सदाधि शुभंकरी, शनिग्रहादिसर्जिका शिवतनोतु पार्वती शुभङ्करी विभाकरी निशाचरी नभश्चरी धराचरी समस्त समस्तसृष्टिचरि तमोहरि मनोहरि प्रगाङ्कमालि सुन्दरि शिवतनोतु पार्वती हे गौरी शङ्करार्थाङ्गी यथात्वशङ्करप्रिया तथा मा करु कल्याणी कान्तकान्तासु दुर्लभाग